चन्द्रशेखर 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 चन्द्र शेखर पाहि चन्द्रशेखर चन्द्र शखरन्द्र शरर चन्द्र रजतादृशेङ्गनिकेतनं सिंजिने कृतपान्नगेश्वरमच्युताननशायकम् श्रीप्रदाब्धपुरात्रयं त्रिदेवालवै ਸਾਹਿਬਾ ਕਿੰ ਕਰੇ ਸ਼ਤਿਈ ਯਮਾ ਚੰਦਰ ਸ਼ੇਖਰ ਚੰਦਰ ਸ਼ੇਖਰ ਚੰਦਰ ਸ਼ੇਖਰ ਪਹਾੜੀਵਾ ਚੰਦਰ ਸ਼ੇਖਰ ਚੰਦਰ ਸ਼ੇਖਰ ਚੰਦਰ ਸ਼ੇਖਰ ਰਾਖਸ਼ਮਾ पादपपपोष्पन्नपदा भुजद्वयं शोभितम् आलोचनजात पावकदग्धवन् मत पिप्रहस्मदेग्धकाले वरं भवनाशणम्

चंद्र शेखर चंद्रशेखर चंद्रशेखर चंद्र शेखर चंद्रशेखर चंद्रशेखर शेखर चंद्र शेखर ाक्षहरं भुजङ्गविभूषणम् शैलराजसुता परिष्कृतं चारुवामकले वरम् चेडनीलगलं पर

न्त कमाश्रितामर कादपं चंद्र शेखर चंद्र शेखर रेश चंद्रवरोना किलापापहारण ਨਾ ਨਾਥ ਯੋ ਤਸਮੰ ਮਿਤੰ ਚੰਦਰਸ਼ੇਖਰ ਮਾਸਰਾ ਦੇਵਾ ਕੀਂ ਕਰੇ ਸਤਿ ਭਈਆ ਚੰਦਰਸ਼ੇਖਰ ਚੰ भगवद गीता तृतीय अध्याय एक थर्ड चैप्टर श्लोक नंबर वन टू ट्वेंटी ओम पार्था प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन प्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वाम् अनुषन्दधामि भगवद्गीते ेषिणीम् वसुदेवाशुतं देवं कंसचाणोरमर्दनम् देवके परमानन्दम् कृष्णं वन्दे जगद्गुरुम् अथ तृतीयोऽध्यायः कर्मयोग अर्जुन उवाच जायसि चित्कर्म नस्ते मता बुद्धिर्जनार्दन तत्किं कर्म घोरे मां नियजयशि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहाय शैवमे तदेकं वद निश्चित्य येन श्रेयाहमाप्नुयां श्रीभगवानुवाच लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सङ्ख्यानं कर्मयोगेन योगिनं न, न कर्म नामनारभ्यं नैष्कर्म्यं पुरुषस्मृते न च सन्नशनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातो तिष्ठत्यकर्मे कार्यते ह्यवशः कर्म, कर्म सर्वप्रभृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थन् विमूढात्मा मिथ्याचार स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभते कर्मेन्द्रियै कर्मयोगम् अशक्तस्य विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्याया शरेर यात्रापि च ते न प्रसिद्धेदकर्मण यज्ञार्थात् कर्मणन्यत्र कर्म कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तशङ्गसमाचर झः यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्वद्धम् एष वस्विष्टकामधु देवनभावयतानेन ते देवा भावयन्तु वः परस्परम् भावयन्तः श्रेयप्रमो पदमवाप्सत इष्टन् देवा दास्यन्ते यज्ञभाविताः तैर्दत्यानप्रदायभ्यो यो भुङ्क्तेस्तेन एवशः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल् विषैः भुञ्जते ते पापा ये पचन्त्यात्मकारणात् भवन्ति भूतानि पर्यन्नादन्नसम्भवः यज्ञाद्भवति पर्यन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मदभवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हजः अभायोरिन्द्रियारामो मोघं पार्थ स जीवति यस्त्वात्मरतिदेव स्यात् आत्मतृप्तस्य मानवः आत्मन्नेव च सन्तुष्ट कर्स कार्यं न विद्यते नैव तस्य कृतेनार्थ नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यापाश्रयः तस्मादसक्तसततं कार्यं कर्म समाचर असक्तह्यचरन् कर्म परमाप्नोति पूरुषः कर्मण्यैवा हि संसिद्धिम् आस्तिता जनकादयः लोकसङ्ग्रहमेवापि शम्पश्यन् कर्तुमर्हसि वसुदेवाश्रुतं देवं कंशचाणोरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरु मूकं करोति वाचालं पङ्गुमलङ्घायते गिरिम् यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु जय श्रीगुरुमहाराजजे के जय जय के जय जय स्वामी जी महाराज जी की जय जय रघुवीर शीतला गंगा माई की जय সঙ্গীত সংগ্রহ পেজ টোয়েন্টি সিক্স ছাব্বিশ ভং খে বিভোর ভোলানাথে जो हरिः ॐ तत्सत् श्रीरामकृष्णार्प नमस्तु